महालक्ष्मीध्यानम् सिन्दूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं कोटीराङ्गदहारकुण्डलकडीसूत्रादिभिर्भूषिताम् हस्ताब्जैर्वसुपात्रमब्जयुगला दर्शौ वहन्तीं पराम् िकाभिरनिशं ध्याये प्रियां शार्ङ्गिणः श्रीभगवति स्तुति प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भव सुप्रीदा ीराभवमद्ग्रहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह सुवर्णवृत्तिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूदिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृद्धिं कुरु मेहे श्री महालक्ष्म्यष्टगम् नमस्तेऽस्तु महामाय श्रीपीठे सुरभोजिदे शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु दे महा नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरि देवी महालक्ष्मी नमोऽस्तु देव सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु दे सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु दे देवि आद्यशक्तिमहेश्वरी योगजे योगसम्भूदे महालक्ष्मि नमोऽस्तु दे स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मिनमोऽस्तु देव पद्मासनस्थिदे देवि परमेशि जगन्माधर्मः लक्ष्मि नमोऽस्तु दे श्वेताम्बरधरे देवि नानालङ्कारभूषिदे जगत्स्थिदे जगन्माधर्मःक्ष्मि नमोस्तु दे महालक्ष्म्यष्टकं स्तोत्रं यः पठेद् सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन् नित्यं महापापविनाशनं द्विकालं यः पठेन् न्यसमृद्धिकृद् त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्नावरदाशुभा महालक्ष्मीध्यानम् सिन्दूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं कोटीराङ्गदहारकुण्डलकडीसूत्रादिभिर्भूषिताम् हस्ताब्जैर्वसुपात्रमब्जयुगला दर्शौ वहन्तीं पराम् ीदां परिचारिकाभिरनिशं ध्याये प्रियां शार्ङ्गिणः श्रीभगवती स्तुति प्रसीद मे महालक्ष्मि सुप्रसीद महाशिवे अचला भव सुप्रीदा स्थिराभवमद्ग्रहे यथा वैकुण्ठनगरे यथा वैक्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह सुवर्णवृत्तिं कुरु मे ग्रहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूदिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृद्धिं कुरु मे ग्रहे श्री महालक्ष्म्यष्टकम् नमस्तेऽस्तु महामाय श्रीपीठे सुरभूजिदे शंखचक्रगदाहस्ते, महालक्ष्मीनमोऽस्तु दे महा नमस्ते गरुडारूढे कोलासुरभयङ्करी सौवपापहरि देवी लक्ष्मी नमोस्तु देव सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवी महालक्ष्मि नमोऽस्तु दे सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिने मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोस्तु दे आद्यरहिदेवि आद्यशक्तिमहेश्वरी योगजे योगशम्भोदे महालक्ष्मी नमोस्तु दे स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मिनमोऽस्तु देव पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्माधर्मः लक्ष्मि नमोऽस्तु दे श्वेताम्बरधरे देवि नानालङ्कारभूषिदे जगत्स्थिदे जगन्माधर्मः नमोऽस्तु दे महालक्ष्म्यष्टकं स्तोत्रं यः पठेद् सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन् नित्यं महापापविनाशनं द्विकालं यः पठेन् न्यसमृद्धिकृद् त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदाशुभा सिन्दूरारुणकान्तिमब्जवसतिम् सौन्दर्यवारान्निधिं कोटीराङ्गदहारकुण्डलकडीसूत्रादिभिर्भूषिताम् हस्ताब्जैर्वसुपात्रमब्जयुगला दर्शौ वहन्तीं पराम् आवीतां परिचारिकाभिरनिशम् ध्यायेत्प्रियां शार्ङ्गिणः प्रसीद मे महालक्ष्मि सुप्रसीद महाशिवे अचला भव सुप्रीदा सुस्थिरा भवमद्गृहे यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सः सुवर्णवृत्तिं कुरु मे गृहे श्री कल्याणवृत्तिं कुरु मे गृहे श्री विभूतिवृत्तिं कुरु मे ग्रहे श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु दे नमस्ते गरुडारूढे कोलासुरभयंगरी, सर्वपापहरि देवी महालक्ष्मीनमोऽस्तु दे सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरि देवी लक्ष्मि नमोऽस्तु दे सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मि नमोऽस्तु दे। आद्यन्तरहिदेवि दे दे आद्यशक्तिमहेश्वरी योगजे योगशम्भूदे महालक्ष्मि नमोस्तु दे स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मि नमोऽस्तु दे। पद्मासनस्थिदे देवि परब्रह्मस्वरूपिणि परमेशि जगन्माधर्महालक्ष्मि नमोऽस्तु दे श्वेताम्बरधरे दे। देवि नानालङ्कारभूषिदे जगत्स्थिदे जगन्माधर्मलक्ष्मि नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नर सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन्नित्यं महापापविनाशनम् द्विकालं यः पठेन् नित्यं धनथान्यसमृद्धिकृद् त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभा